श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामाकः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं चामुमां व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुना समायुधि युयुद्धानो विराटस्य द्रुपदस्य महारथः दृश्यकेतुस्य कितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः युद्धामन्यस्य विक्रान्तः उत्तमोजास्य वीर्यवान् सौभद्रो द्रौपदेयस्य सर्व एव महारथः। अस्माकं तु विशिष्टाये तानि भूता द्विजोत्तमा नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वत्थामादिकर्णस्य सौमद्धत्तिस्तथैव च अन्ये च बाहवः शूरा मदद्दे त्यक्तजीविताः नानाशास्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषं बलं भीमाभिरक्षितम् आयनेषु च सर्वेषु यथा भागामवस्थिताः भीष्ममेवाभिरक्ष्यन्तु भवन्तः सर्व एव हि तस्य सञ्जनयान् हर्षं कुरु वृद्धाः पितामहा सिंहनादं विनज्योषेह शङ्खं दद्मो प्रतापवान् ततः शङ्कास्य भैर्यास्य पणवानका गोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मोलोऽभवत् ततः श्वेतैर्युक्ते महती स्यान्ध्यने स्थितो माधवाः पाण्डवाश्चैव दिव्यो शङ्को प्रदद्मुतुः पाञ्चाजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवस्य सुघोषो मणिपुष्पकौ काश्यस्य परमेश्वासः शिखण्डी च महारथः दृष्ट्यद्धुर्मो विराटस्य सात्यकीश्च पराजितः द्रुपदो द्रौपदेयस्य सर्वशः पृथिवीपते सौभद्रास्य महाबाहुः शङ्खान् दद्मो पृथक् पृथक् सघोषोऽर्थराष्ट्राणां हृदयानि व्यधारयत् नभस्य पृथिवीं चैव तुमूलो व्यानुनादयान् अदव्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवाः
ऋषिकेशं तदा वाक्यम् इदामहामहीपते। अर्जुन उवाच सेनयो उभयोर्मध्ये रथं स्थापयामेच्युता यावदेतान्निरीक्षेऽहम् योद्धुकामानवस्थितान् कैमर्या सह योद्धव्यम् अस्मिन् रणसमुद्यमे योऽस्य मानानवेक्षेऽहम् य एतेऽत्र समागताः धार्ता राष्ट्रस्य दुर्भेद्यः युद्धे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्र पश्यास्थितान् पार्थः पितॄणादा पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् स्तम्भीस्तथा स्वसुरान् सुहृदश्चैव सेनयो उभयोरपि तान् समीक्ष स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषिदन्ता इदमब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुष्यं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपादुस्या शरीरे मेरो महर्ष च जायते गाण्डीवं संस्रते हस्तान् त्वश्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितम् ओ राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्रः तदैव च पितामहः मातुलः स्वसुरः पौत्रः स्याला सत्सम्बन्धिनस्तदा एतन्नाहन्तुमिच्छामि ज्ञातोऽपि मधुसूदन आपि त्रैलोक्यराज्यस्य हेतोनः किं नु मही कृते निहत्या धार्तराष्ट्रानः कप्रीति स्यार्जनार्दन पापामेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नरः वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यज्ज प्रेतेन न पश्यन्ति लोभोपाहत चेतसः कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञायामस्मभिः पापादस्मान्निवर्तितुं कुलक्षया कृतं दोषं प्रपश्याभि जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मा नष्टे कुलं कृत्वा अधर्मोऽभिभवाच्युता अधर्माभिभवात् कृष्ण प्रद्युष्यन्ति कुलस्त्रियः स्त्रीषु दुष्यासु वर्षेया जायते वर्णशङ्कराः शङ्करो नरक एव कुलज्ञानं कुलस्य च पतन्ति पितरो वेषां
लुप्ता पिण्डोदक्रियः दोषैरैते कुलज्ञानं वर्णशङ्कराकारकैः उत्सध्याञ्चे जातिधर्माः कुलधर्माश्च संस्मिताः उत्सन्ना कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यानुशुश्रुमा अहो बता महत्पापं कर्तुं व्यवस्थितान् वयं यद्राज्यासुकलोभेन हन्तुं स्वजनमुज्यतः यादिमामा प्रतीकारम् अशस्त्रं शस्त्रपानायः धार्ता राष्ट्राराणे हन्युः तन्मे क्षेमतरं भवेत्। जय उवाच एवामुक्तार्जुना साङ्ख्ये रथोपस्था उपविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः समाप्तः। ॐ शान्ति शान्ति शान्तिः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तं तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषिदन्तामिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच उत स्वाकस्मलमिदं विषमे समुपस्थितम् आनार्याजुष्टमास्वर्ग्यम् अकीर्तिकरमर्जुन क्लैम्यम् अस्मगमाः पार्थ नैतद्वायु प्रपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरुणा हत्वा हि महानुभावान् श्रेयो भोक्तं भोक्ष्ये महीहलोके हत्वार्धा कामांस्तु गुरुनिहैव भुञ्जीया भोगान् रुधिरप्रदिग्धधान् न चैताद्विद्मः कतरन्नो गर्यः यद्वा जयेम यादिवानो जयेयुः यानेवा हत्वा नाजिजीविषामः देव स्थिताः प्रमुखे धार्ता राष्ट्रः कार्पण्या दोषोपहत स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेतः यच्चेयासा निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुज्यत् यच्चोकमृच्चोषणमिन्द्रियाणाम् आवाप्य भूमा वसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यं। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं पुरकेशः परं तपः न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयो उभयोर्मध्ये विशिरन्तामिदं वचः। श्रीभगवानुवाच असोच्यानव्यसोचत्वं प्रज्ञावादांश च भाषसे गतासूनागतासूञ्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं नेमे जानादीपाः न चैवा न भविष्यामः सर्वे वयामतः परम्। देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्तरप्राप्तिः धीरशस्त्र न मुह्यति। मात्रा स्पर्शासु कौन्तेय शीतोष्ण सुख दुःखदाः आगामापायिनो नित्याः तां स्थितिक्षस्व भारत। यं हीनाद्यदयं त्रेत्रे पुरुषं पुरुषशर्भा समदुःखा सुखं धीरं सोमृतात्वाया कल्पते
न सतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्ट्वान्तः त्वनयो सत्त्वादस्यभिः अविनाशी तु तद्विद्धि येन सर्वमिदं तत्तं विनाशमव्यया सस्यान कच्चित् कर्तुमर्हति अन्तवन्ता इमे देहः नित्यासोक्तो शरीरिणः अनासीनो प्रमेयस्य तस्मात् बुद्ध्वा स्वा भारत या एनं वेत्ति हन्तारं यास्यैनं मन्यते हतम् उभ्यौ तौ न विजानीतः न्यायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् न्यायं भूत्वा भविता वा भूयः अजो नित्या शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदविनाशीनं नित्यं यायेनामजामव्ययं कथं स पुरुषः पार्था तं घातयति हन्तिकं वासांसि जीर्णानि यदा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अचेद्यो यमादाह्यो यम् अक्लेद्यो शोष्या एव च नित्या सर्वगताः स्थाणुः अचलोऽयं सनातनः अव्यक्ताया मां चिन्त्यो यम् अविकार्यो यमुच्यते तस्मादेवं विदित्वेनं नानुशोचितुमर्हसि अदा चैवं नित्या जातं नित्यं वा मन्यसे मृतं तदापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येतेन न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्ता मध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यावत् पश्यति तच्चिद्धेनम् आश्चर्यावद्वद्वद्वदै तदैव चान्यः आश्चर्यावश्यैमन्यः शृणोति श्रुत्वापेनं वेद न चैव कच्चित् देहि नित्यामवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मामपि चावेक्षेण विकम्पितुमर्हसि धर्मार्थी युद्धाचेयोऽन्यत् क्षत्रियस्य न विद्यते यादृच्छाया चोपापन्नं स्वर्गाद्वारा मापावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृश्यम् अथा चैवं इमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमावाप्स्यसि अकीर्तिं चापि भूतानि कदायिष्यन्ति ते व्ययं सम्भावितस्या च कीर्तिः मरणादतिरिच्यते भयद्राणातु परतं मन्यन्ते त्वां महारथाः येषां च त्वां बहुमातः भूत्वा यस्यासि लाघवाम् आवास्यावाधां च बहुन् वदिष्यन्ति तव हिताः निदन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुद्दिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमावाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे द्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्त्री प्रत्यावायो न विद्यते स्वल्पमपस्य धर्मस्य
त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धायो व्यवसायिनां यामिमां पुष्पितां वाचां प्रपद्या विपश्चिताः वेदवाधारताः पार्थ नन्यथास्तीति वादिनः कामात्मानः स्वर्गापराः जन्म कर्माफलाप्रदं क्रियाविशेषबाहुलां भोगैश्वर्यागतिं प्रति भोगैश्वर्याप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधानौ विधीयते त्रैगुण्या विषया वेदः निस्त्रैगुण्यो भवार्जुन विद्वान्तो नित्यासक्तास्तो निर्योगाक्षेम आत्मवान् यावानार्था उदापाने सर्वथा सम्प्लूतोदके तवान् सर्वेषु वेदेषु ब्रह्मण्यस्याभिजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्माफलहेतुर्भूः मा ते सङ्गोऽस्त्वा कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यावारं कर्म बुद्धियोगात् धनञ्जय बुद्धो शरणमन्विच्छ कृपाणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृता दुष्कृते तस्माद्योगाय युज्यस्व योगाः कर्मासु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धा विनिर्मुक्ताः पदं गच्छन्त्यनानामयम् यादते मोहकलिकं बुद्धिर्यतितरिष्यति तदा गतांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रातिपन्ना ते यदा तस्याति निश्चला समाधावाचला बुद्धिः तदा योगामावाप्यसि अर्जुन उवाच सितप्रज्ञस्य का भाषा समाधितस्य केशव सितदीहा किं प्रबाहेत किमसीता व्रजेत किम् श्रीभगवानुवाच प्रजाहोति यथा कामान् सर्वान् पार्था मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञश्च धोष्यते दुःखेषु धनुद्विग्मनः सुखेषु विगतस्पृहः वीतरागाभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानपि स्नेहाः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहारते छायां कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणि इन्द्रियार्भेज्यः तस्य प्रज्ञा प्रतिष्ठिताः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवज्यं रसोपस्य परं दृष्ट्वा निवर्तते यततोऽपि कौन्तेय पुरुषस्य विपश्चिताः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयाम्य युक्त आसीत मत्परः वशेषि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता जायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गाः सञ्जायते कामः कामक्रोधोद्विजायते क्रोधोद्भवति सम्मोहः सम्मोहः स्मृतिविभ्रमणः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषायुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मावस्यैर्विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो ह्यासु बुद्धिः पर्यावतिष्ठिते नास्ति बुद्धिरायुक्तस्य न चायुक्तस्य भावना न च भावायतः शान्तिः अशान्तस्य कुतो सुखम् इन्द्रियाणां हि चरतं यन्मनोनु विधीयते तदस्य हारति प्रज्ञां वायुर्नवमी मीमांभसा तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियाभेज्यः तस्य प्रज्ञा प्रतिष्ठिताः
यानि सा सर्वभूतानां तस्यां जाग्राति संयामि यस्यां जाग्राति भूतानि सा निशा पश्यतो मुनेः अपूर्वमानमचल प्रतिष्ठं समुद्रामापाः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामाकामी विहाय कामान् यः सर्वान् मां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्रह्मी स्थिताः पार्था नैनं प्राप्या विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयदशोऽध्यायः समाप्तः। ॐ शान्ति शान्ति शान्तिः। ॐ श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायासि चेत् कर्मणस्ते माता बुद्धिर्जनार्दन तक्किं कर्माणि घोरे मां नियोजयसि केशव यामि श्रेणेव वाक्येन बुद्धिं मोहायसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कच्चिक्षणामपि जातु तिष्ठत्या कर्मकृत् कार्यते ह्यावासः कर्म सर्वसः प्रकृतिजैर्निर्गुणैः कर्मेन्द्रियाणि संयम्य या आस्ते मनसा स्मरान् इन्द्रियार्थान् विमूढात्मा मिथ्याचारा स उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्ता स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि चातेन प्रसिद्ध्यते धा कर्मणः यज्ञार्थात् कर्मण्योऽन्यत्र लोकोऽयं कर्मबन्धनः तदार्थं कर्म कौन्तेय मुक्ता सङ्गसमाचरा सः यज्ञाः प्रजा सृष्टा पुरोवाच प्रजापतिः अनेन प्रशविश्वध्वम् एषा वो सृष्टा कामादुक् देवान् भावयातानेन ते देवा भावयन्तु वः परस्परं भावयन्ताः श्रेयाः परमवास्यदाः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञा भाविताः तैतर्थाना प्रदायभ्योः यो भुङ्क्ते सेना एव सः यज्ञासृष्टासिना सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापाः ये पचां त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवाः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तायति यतिह यः अघायु इन्दिरामाः मोघं पाता स जीवति।
यस्वात्मा रतिरेव स्यात् आत्मा तृप्तस्य मानवः आत्मन्येवाच्च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्या कृतेनार्थः न कृते नेहा कश्चन न चास्या सर्वभूतेषु कच्चिद्दत्ता व्यापाश्रयाः तस्मादासक्ता सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैवाह संसिद्धिम् आस्थिता जानकादायः लोकसङ्ग्राहमेवापि सम्पस्यान् कर्तुमहर्षि यद्यथाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते नेमे पार्था स्थिता कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तामावाप्तव्यं वर्ता एव च कर्मणि यादिह्यावं न वर्तेय जातु कर्मण्यतन्त्रितः मम वर्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः उस्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं संकर्यस्य च कर्तास्यम् उपाहन्यामि महाप्रजाः सक्ताः कर्मण्या विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्ताः चिकीर्षोर्लका संग्राहम् न बुद्धिभेदं जानायेत् अज्ञानं कर्म संघिनां जोषायेत् सर्वकर्माणि विद्वान् युक्ता समाचरान् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मा विभागयोगः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः संज्ञाते गुणकर्मासु ताना कुस्सन्ना विधो मन्थान् कुस्सन्ना भिन्ना विचलायेत् मयि सर्वाणि कर्माणि सन्न्यासात् आत्मचेतसा निरासी निर्ममो भूत्वा युद्धस्वा विगतज्वरः एमे मतामिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयान्तः मुच्यन्ते तेऽपि कर्मभिः एत्वेतादभ्यासूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानाभिमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानासि प्रकृतिं यान्ति भूतानि निग्रहाः किं करिष्यति इन्द्रियास्येन्द्रियास्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्हावसमागच्छत् तौ हस्या परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अदाकेन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नापि वर्षेय फलादिवा नियोजितः श्रीभगवानुवाच कामा एषा क्रोधा एषा रजोगुणा समुद्भवः महासनो महापात्मा विद्वेनामिह वैरिणां धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यथोल्बानावृतो गर्भः तदा तेनेधमावृतम् अवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामारूपेण कौन्तेय दुष्परेणानलेन च इन्द्रियाणि मदो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्वेष्या ज्ञानामावृत्य देहिनां तस्मात् त्वामिन्द्रियाण्याधौ नियम्य भरतर्षभा पानं प्रजाहिह्येनं ज्ञानाविज्ञाननाशनं
इन्द्रियाणि परं याहुः इन्द्रियैभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परसस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्थाप्यात्मानमात्माना जहि शत्रुं महाबाहो कामारूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयदशोऽध्यायः समाप्तः। ॐ शान्ति शान्ति शान्तिः। इति श्रीमद्भगवद्गीता अदचतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मानवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेहा महता योगो नष्टाः परं तपा स एवायं मया तेऽध्या योगः प्रोक्तः पुरातनः भोक्तोऽसि मे सखा चेति रहस्यं हेतुदुत्तमम्। अर्जुन उवाच अपारं भवतो जन्म परं जन्मा विवस्वतः कथमेतद्विजानीयं त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्था परं तप अजोऽपि सन्नाव्यायात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवायात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागाभयक्रोधः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूतमद्भावमागताः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्ता इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्यं मया स्पृष्टं गुणकर्मा विभागसः तस्य कर्तारमपि मां विद्य कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्माफले स्पृहा इति मां यो बीजानाति कर्म भिन्ना स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यापि बोधव्यं च विकर्मणः अकर्मण्यस्य बोधव्यं गहना कर्मणो गतिः कर्मण्या कर्मयः पश्यत् अकर्माणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्ताः कृत्सन्ना कर्मकृत् यस्य सर्वे समारम्भाः
कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधाः त्यक्त्वा कर्माफलासङ्गं नित्यातृप्तो तृप्ता निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैवा किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यादृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमश्चरः तमसिद्धावसिद्धौ च कृत्वापि नानिबध्यते गतासङ्गस्य मुक्तस्य ज्ञानावस्थिता चेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैवातेन गन्तव्यं ब्रह्मकर्मा समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञा वापरे यज्ञं यज्ञेनैवोपजुह्वति स्तोताद्रीन्द्रियाण्यान्ये सम्याग्निषु जुह्वति शब्दादीन् विषयान्यान्ये इन्द्रियाग्निषु जुह्वति सर्वेन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मा संयमयोगाग्नो जुह्वाति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञस्य यतता संश्रितव्रतः आपाने जुह्वाति प्राणं प्राणे पानं तथा परे प्राणापानागतिरुद्ध्वा प्राणायामापरायणः अपारे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदाः यज्ञक्षपितकल्मषः यज्ञासिष्टामृतभुजः यान्ति ब्रह्मा सनातनम् नायं लोकस्य यज्ञस्य कुत्योऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमया यज्ञात् ज्ञानयज्ञः परं तपः सर्वकर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यान्ति ते ज्ञानं ज्ञानिना सत्त्वदर्शिनः यज्ञात्वा पुनर्मोहम् एवं यस्यासि पाण्डव एनाभूतान्यशेषेण लक्ष्यस्यात्मन्यधो मयि आपि चेदसि पापेभ्यः सर्वेभ्यः पापाकृत्तमः सर्वं ज्ञानाप्लवेनैव वृजिनं सन्तरिष्यसि यथा दांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसाक्षात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्वयं योगसंसिद्धः कालेनात्मानि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति आज्ञस्य श्रद्धादानस्य संसायात्मा न विनश्यति न्यायं लोकस्ति न परः न सुखं संशयात्मनः योगासन्न्यास्तकर्माणां ज्ञानासञ्छिन्न संशयम् आत्मावन्तं न कर्माणि निबद्धन्ति धनञ्जया स्मादज्ञानसम्भूतं हृष्टं ज्ञानासीनात्मनः। ॐ इति श्रीमद्भगवद्गीता अध पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्चेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासं कर्मयोगस्य निःश्रेयसकरावुभौ
तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयस्य नित्यसन्न्यासी यो नाद्वेष्टि न काङ्क्षति। निद्वान्दो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथर्बालाः प्रवदन्ति न पण्डिताः। एकामप्यास्थिता सम्यक् उभयोर्विन्दते फलम्। यः सांख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः। योगायुक्तो मुनिब्रह्मा न चिरेणाधिगच्छति। योगायुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मभूतात्मा कुर्वन्नापि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्यन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृहन् उन्मिषन् निमिषन्नपि। इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयान्। ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः। लिप्यते न स पापेन पद्मपत्रामिमाम्बसा। कायेन मनसा बुद्ध्या कैवल्य इन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्ताः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्ताः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यासस्ते सुखं वसि। नवद्वारे पुरे देहि नैव कुर्वन्न कारयान्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानम् येषां नाशितमात्मनः। तेषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्धाया सदात्मानः तन्निष्ठा सत्परायणः। गच्छन्ता पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि। सुनिश्चैव स्वपाके च पण्डिता समदर्शिनः। ह्यहैव तैर्जितः सर्गः तेषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्माणि ते स्थितः। न प्रहृष्यते प्रियं प्राप्य नो द्विजे प्राप्य चाप्रियम्। स्थिरा बुद्धिरसाम्रूढः ब्रह्मविद् ब्रह्माणि स्थितः। बाह्यास्पर्श्य सक्तात्मा विञ्जतात्मानि यः सुखम्। स ब्रह्मा योगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगः दुःखायो नाय एव ते। आद्यन्तावन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति हैव यः सोढुं प्राक् शरीराभिमोक्षणात्। कामक्रोधोद्भवं वेगं स युक्ता स सुखी नरः। योऽन्तसुखोऽन्तरारामः तदान्तर्ज्योतिरेव यः। स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः। छिन्नद्वैधायतात्मानः सर्वभूताहिते रतः। कामक्रोधो वियुक्तानां यतीनां यतचेतसाम्। अभितो ब्रह्मनिर्वाणं
वर्तते विदितात्मनः स्पर्शन् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षापरायणः विगतेच्छा भयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चदशोऽध्यायः समाप्तः। ॐ शान्तिः शान्तिः शान्तिः।